ओं श्री गुरुभ्यो नमः। हरि ओं गणानान्त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदा आनशृण्वन्नोतभिस्सेददातनं श्रीमन्महागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रजवतु श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरि ओं यस्यो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संस्मरणात् पुंसां सर्वतो जयमङ्गलं। शुक्लां वरधरं विष्णुं जयवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदैव विद्याबलं दैवबलं तदेव लक्ष्मीपते ते ह्रियगुं स्मरामि। यत्र योगीश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवनीतिर्मतिर्मम स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमजन्नित्यं व्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलं। तेषां हृदिस्थो भगवान् मङ्गलाय तनुं हरिः लाभस्तेजां निजस्तेजां कुतस्तेजां पराभवः येषां वन्दे वरश्यामो हृदयस्थो जनार्दनः। आपदामुपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूजो भूजो नमाम्यहं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। श्रीलक्ष्मीनारायणाभ्यां नमः। वाणी हिरण्यगर्भाभ्यां नमः। शचीपुरन्दराभ्यां नमः। अरुन्धते वसिष्ठाभ्यां नमः। श्रीसीतारामाभ्यां नमः। सर्वेभ्यः महाजनेभ्यः नमो नमः। अपवित्र पवित्रो वा दर्भावस्थांगतो विवाजस्परेत् पुण्डरीकाक्षमतवाक्याभ्यन्तरश्रुतिः पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः। आचम्य केशवाय स्वाहा। ओं नारायणाय स्वाहा। ओं माधवाय स्वाहा। गोविंदाय नमः। विष्णवे नमः। मधुसूदनाय नमः। त्रिविक्रमाय नमः। वामनाय नमः। श्रीधराय नमः। ऋषिकेशाय नमः। पद्मनाभाय नमः। दामोदराय नमः। दंकर्षणाय नमः। वासुदेवाय नमः। प्रद्युम्नाय नमः। निरुद्धाय नमः। पुरुषोत्तमाय नमः। दोक्षणाय नमः। नारसिंहाय नमः। अच्युताय नमः। जनार्दनाय नमः। उपेन्द्राय नमः। हरये नमः। श्रीकृष्णाय नमः। कृष्णपरब्रह्मणे नमो नमः। उत्तिष्ठन्तु भूतविजाताः यते भूमिभारकाः एतेषां विरोधेन ब्रह्मकर्म समारभे प्राणायामे विनियोगः। मम उपात यजमानस्य उपात तमस्तदुर्दक्षय द्वारा परमेश्वरमुद्दिश्य परमेश्वर प्रीत्यर्थं शुभे शोभने मुहूर्ते महाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीय प्रार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे विन्ध्यस्य उत्तरदिग्भागे आर्यावर्तैकदेशे अवमुक्तवाराणसी क्षेत्रे असिवर्णयोः मध्ये आनन्दवने महाश्मशाने गौरीमुखे त्रिकण्टकविराजिते भागीरथ्याः पश्चिमे तीरे उत्तरवाहिन्याः ब्रह्मणाळे महामणिकर्णिका क्षेत्रे विश्वेश्वरादित्रयस्त्रिंशत्कोटिदेवता गोब्राह्मण हरिहर गुरुचरण सन्निधौ अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन स्वस्ति श्रीजो भगवन्नाम संवत्सरे उत्तरायणे शिशिर ऋतो माघमासे कृष्णपक्षे एकादश्यां वादरः वादरस्तु सौम्यवादरे शुभवादरे शुभनक्षत्र शुभयोग शुभकर्ण एवं गुण विजयधर्मतिष्ठायां शुभतिथौ परमेश्वरमुद्दिश्य परमेश्वर प्रीत्यर्थं विश्वेश्वरादित्रयस्त्रिंशत्कोटिदेवतामुद्दिश्य विश्वेश्वरादित्रयस्त्रिंशत्कोटिदेवता प्रीत्यर्थं భక్తమహాశయులందరికీ కూడా విజ్ఞప్తి. అత్యంత పరమ పవిత్రమైనటువంటివి సప్త మోక్షపురులలో ఒకటైనటువంటి కాశీపట్టణమున మహాశివరాత్రి పర్వదినాన్ని పురస్కరించుకొని మన నిత్రా క్యాలెండర్ యాప్స్ వారు కాశీలో హరిశ్చంద్ర ఘాట్ హనుమాన్ ఘాట్ వద్ద గల కంచి కామకోటి మందిరం వద్దన ఈ రోజు నుంచి త్రయాన్హికంగా అంటే 3 రోజుల పాటు అత్యంత వైభవోపేతముగా మహాశివరాత్రి కార్యక్రమాన్ని చేయడానికి సంకల్పం చేసి ఉన్నారు. అందులో భాగంగా ఎవరైతే ఈ సేవలో పాల్గొంటూ ఉన్నారో వారి అందరి యొక్క గోత్రనామములన్నీ కూడా ఇక్కడ చెప్పడం జరుగుతూ ఉన్నది. అందరూ కూడా శ్రద్ధాళువులై ఈ కార్యక్రమాన్ని భక్తి శ్రద్ధలతో వీక్షిస్తూ మనస్సులో చక్కగా కాశీ విశ్వేశ్వరాయ నమః అనేటువంటి నామాన్ని చక్కగా స్మరణ చేస్తూ భక్తి శ్రద్ధలతో కార్యక్రమాన్ని వీక్షించి స్వామివారి యొక్క పరిపూర్ణమైనటువంటి అనుగ్రహాన్ని పొందవలసిందిగా విజ్ఞప్తి చేస్తూ ఉన్నాం.
श्रीमान् श्रीमतः गोत्रः गौतमस गोत्रोद्भवस्य गुरुसु अच्युतनाम सोमयाजुलु नामधेयस्य जानकी नाम्याः शिवप्रशान्त नामधेयस्य उमावेङ्कट श्रीदेवी शिवानी शङ्करी नाम्याः सह कुटुम्बानां वनदलमहर्षगोत्रोद्भवस्य कुसुम मणिरत्नं नाम्याः कुसुम सस्यराणी नाम्याः सह कुटुम्बानां पैडपालगोत्रोद्भवस्य जनपाल सिंहाद्रन् नामधेयस्य व्यापाराभिवृद्ध्यर्थम् आरोग्यसिद्ध्यर्थं सुजातनाम्याः आरोग्याभिवृद्ध्यर्थं सायिकात् नामधेयस्य विद्याभिवृद्ध्यर्थम् आरोग्याभिवृद्ध्यर्थं सुष्मश्री नाम्याः विद्याभिवृद्ध्यर्थम् आरोग्याभिवृद्ध्यर्थं मोहन कृष्णनामधेयस्यातः कुटुम्बानां यडवल्ली अप्पाराव शर्मनामधेयस्य भरद्वाजगोत्रोद्भवस्य यडवल्ली अप्पाराव नामधेयस्य विजयलक्ष्मी नाम्याः तः कुटुम्बानां प्रांची मृदुगोत्रोद्भवस्य श्रीगाजबाल राजु नामधेयस्य धर्मपत्नी अनुराधा नाम्याः रविश्रीलता ऋतुषणा नाम्याः तः कुटुम्बानां भरद्वाजगोत्रोद्भवस्य यडवल्ली अप्पाराव शर्मनामधेयस्य विजयलक्ष्मी नाम्याः तः कुटुम्बानां ताटिपल्लगोत्रोद्भवस्य कोलसानि नरेन्द्र नामधेयस्य दावणी नाम्याः मम देवा विहवे सन्तु सर्व इन्द्रावन्तो मरुतो विष्णुरग्निः ममान्तरिक्षमुरुगोपमस्तु मह्यं वातः पवतां कामे अस्मिन् मयि देवाद्रविणमायजन्तां मय्याशीरस्तु मयि देवहूतिः दैव्याहोतारावनिषन्त पूर्वेर्ष्टात्यामधनुवा सुवीराः मह्यं यजन्तो मम यानि हव्यागोदिस्सत्यामनसो मे अस्तु येनो मालिकाङ्गतमच्चनाहं विश्वे देवासो अधिवोचता मे देवीर्षडुर्वीरुणकुरुणाथ विश्वे देवास इह वीरयत्वं माहात्महि प्रजया मातनोभिर्मारधामद्विषते सोमराजन् अग्निर्मण्यं प्रतिनुदन् पुरस्तादभ्यो गोपाः परिपाहि नस्त्वं प्रत्युञ्चायन्तु निगुढः पुनस्ते वैशान्तिर्तं प्रबुधा विनेशतु दाताधातॄणां भुवनस्य यस्मतिर्देवगो सवितारमभिमानम् इमै यज्ञमश्विनो भा बृहस्पतिर्देवाः पान्तु यजमानन्यर्थात् गुरुव्यजानो महिषः शर्म यगोधदग्निर्हवे पुरुहूतः पुरुक्षो कणप्रयाणे हर्यश्वमृणयेन्द्रमानो रीलिशोमापरादाः येन सपत्ना अपदे भवन्निन्द्राग्निभ्यामवबाधामहे तान् वदवो रुद्रादित्या उपरि स्पृशम्भोऽग्निं चेत्तारमधिराजमग्निम् सर्वान्तमिन्द्रममुदो हवामहे योगो निधनदिदश्वरिभ्यः इमन्नो यज्ञं विहरेतु शस्वात्युर्मो हरिवो मेदिनन्त्वा यो देवानां प्रथमं पुरस्ताद् विश्वाधियो रुद्रो महर्षिः हिरण्यगर्भं पश्यत जायमानगोदनो देवः शुभया स्मृत्या संयुनक्तु यस्मात्परन्ना परमस्ति किञ्चित् यस्मान्नानीयो न ध्यायोऽस्तिदस्थितो वृक्ष इव स्तब्धो दिविदस्तत्येकस्तेनेदं पूर्णं पुरुषेण सर्वम्
न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेण नाकन्निहितं गुहायां विभ्राजते दत्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थात् सन्न्यासयोगाद्यतयः शुद्धात्मा हे ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ति सर्वे वक्रं विपापं परमेष्वभूतं यत्पुण्डरीकं पुरमध्यतद्गुत्थौ तत्रापि दक्रं गगनं विशोकस्तस्मिन् यजन्तस्तदुपाधितं यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिरेनस्य यः परस्य महेश्वरः स्वस्ति श्रीमदखिलभूमण्डलालङ्कारत्रयस्त्रिंशत्कोटिदेवता सेवित श्रीकामाक्षी देवी सनाथा श्रीमदेकाम्रनाथ श्रीमहादेवे सनाथा श्रीहस्तगिरिनाथ साक्षात्कार परमाधिष्ठान सत्यव्रत नामांकित कांची दिव्य क्षेत्रे शारदा मठ सुस्थितानाम् अतुलित सुधार समाधुर्य कमलासन कामिनी धम्मिल्ल संफुल्ल मल्लिका मालिका निष्यन्द मकरंद धरी सौवस्तिका विजृंभणानंद तुंदिलित मनीषि मंडलानाम् अनवरताद्वैत विद्या विनोद रसिकानां निरन्तरालंकृतीकृत शांतिदान्ति भूम्ना सकल भुवन चक्र प्रतिष्ठापक श्रीचक्र प्रतिष्ठा विख्यात यशोलंकृतानां निखिल पाषंड षंड कंटकोद्घाटनेन विशदीकृत वेद वेदांत मार्ग षण्मत सर्वकार्येषु नास्ति तेषाममङ्गलम् येषां हृदिस्थो भगवान् मङ्गलायतनं हरिः लाभस्तेजां जयस्तेजां कुतस्तेषां पराभवः येषामिन्दीवरस्यामो हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते स्वजातवेदोपघ्नन्निरुतिं मम पशोगश्च मक्ष्यमावह जीवनं च दिशो दिशा त्रिवर्तसंयुक्तं वह्निनादोचितं प्रिया गृहाणमङ्गलं दीपं त्रैलोक्यतिमिरापः दीपं प्रयच्छामि देवाय परमात्मने त्राहि मां नरकात् घोरात् दिङ्गज्योतिर्नमोऽस्तु ते दीपं प्रज्वाल्या दीपाधिष्ठानदेवतादे चिच्छक्त्यै नमः गन्धपुष्पाक्षतान् समर्पयामि नमस्कुर्यात् श्रीलक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः श्रीमन्दराभ्यां नमः अरुन्धती वसिष्ठाभ्यां नमः श्रीसीतारामाभ्यां नमः सर्वेभ्यो महाजनेभ्यो नमो नमः अत्र वेदिकास्थितानेक विद्वन्महाजनेभ्यो नमः त्रिराचामेत् ओगु स्वाहा ओगु स्वाहा ओगु स्वाहा सकृदुपस्पृश्य यत्सव्यं पाणिं पादौ प्रोक्षति धिरश्चक्षुषीनादिके श्रोत्रे उत्तिष्ठन्तो भूतपिशाचाः एते भूमिभारकाः एतेषामविरोधेन ब्रह्मकर्म समारभे प्राणायामे विनियोगः ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ ज्योतिरसमृतं ब्रह्म भूर्भुवस्वरो భక్త మహాశయులందరికీ కూడా విజ్ఞప్తి, పరమ పవిత్రమైనటువంటి కాశీ పట్టణంలో నేటి నుంచి 3 రోజుల పాటుగా ప్రజాధిక దీక్షగా మన నిద్రా క్యాలెండర్ యాప్స్ వారు కాశీ పట్టణంలో గల హరిశ్చంద్ర ఘాట్ హనుమాన్ ఘాట్ వద్ద గల కంచి కామకోటి మందిరం వద్దన అత్యంత వైభవోపేతముగా
మహాశివరాత్రి పర్వదినాన్ని పురస్కరించుకొని అనేకానేక కార్యక్రమాలన్నీ కూడా చేయడానికి సంకల్పం చేయడం జరిగి ఉన్నది. అందులో భాగంగా మొట్టమొదటి నుంచి ఈరోజు ప్రాతకాలం నుంచి కూడా ఎవరైతే ఈ సేవలో పాల్గొంటూ ఉన్నారో వారి అందరి యొక్క గోత్రనామములన్నీ కూడా స్వామివారి దగ్గర ఆచార్యవరులందరూ కూడా చెప్పడం జరుగుతూ ఉన్నది. ఇక్కడి నుంచి కూడా గణపతి పూజ, వైదిక పుణ్యాహవాచన, మండపారాధన అనేటువంటి ఇంద్రశుద్ధో నాగహి శుద్ధశుద్ధాభిరోతి జ్యోతిర్నమోస్తుతే. దీపం ప్రజ్వాల్య దీపాధిష్టాన దేవతాయై చిచ్చక్యై నమః. గంధపుష్పధూపదీప నైవేద్యం. ఓం ప్రోక్ష్య పరిశిచ్య పుండరీకాక్ష గోవింద వాసుదేవ జనార్దన మయార్పితమింద్ర విజం పవిత్రం కురు సర్వదా. దేవదేవతాభ్యో నమః. మృతపదార్థం నివేదయామి. సమస్తోపదారార్థో అక్షతాన్ సమర్పయామి. ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. పార్వతీపతయే. హరేభ్యో ఘోరఘోరధరేభ్యః తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి. ఈశానः సర్వవిద్యానామీశ్వరः సర్వభూతానాం బ్రహ్మాధిపతిర్బ్రహ్మణోऽధిపతిర్బ్రహ్మా శివో మే అస్తు సదా శివో. తస్య ప్రకృతిలీనస్య యః స మహేశ్వరः. యాని కాని పాపాని జన్మాంతరకృతాని తాని తాని ప్రణశ్యంతే ప్రదక్షిణ పదే పదే పాపోహం పాపకర్మాహం పాపాత్మా ఆయుమాన్ కృపజాదేవ శరణాగత వత్సలాన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్య భావేన రక్ష రక్ష మహేశ్వర. కాశీ విశాలాక్షి అన్నపూర్ణాదమేద విశ్వనాథాయ నమః. మనసా ఆత్మప్రదక్షిణ నమస్కారాన్ సమర్పయామి. ప్రార్థన నమస్కారం సమర్పయామి. ఛత్రమాచ్ఛాదయామి. తామరాభ్యాం వీజయామి. ఓం ఆశాస్తే జన్యజమానోసౌ ఆయురాశాస్తే ప్రజాస్తమాశాస్తే తవనశ్యామాశాస్తే ఉత్తరాం దేవయజ్ఞామాశాస్తే భూయో హవిష్కరణమాశాస్తే దివ్యం ధామాశాస్తే విశ్వం ప్రియమాశాస్తే యదనేన హవిజాశాస్తే తస్మై దేవారాసంతా తదగ్నిర్దేవో దేవేభ్యో మనతే వయమగ్నేర్మానుషాః సంజవేతంచ ఉభేతనో ఆద్యావా పృథివీ అగోహతస్పాదా జగతిర్వామస్యేతంచ నమో దేవేభ్యః. చామరాభ్యాం విజయామి. నిత్యం ధృతిగామి. గీతం శ్రామయామి. వాద్యాన్ ఘోషయామి. సమస్తరాజోపచార దేవపచార భక్తిపచార పూజాం పరికల్పయామి. यस्य स्मृत्यादनामोक्तमपूजा क्रियादिशन्योनो सम्पूर्णताजात सत्यावन्दे तमत्कृतं मन्त्रहीनं क्रियाहीनं भक्तिहीनं महेश्वर यत्पूजितं मयादेव परिपूर्णं तदस्तुते. ध्यानावाहनादि यथा नित्योपचार पूजया भगवान् सर्वात्मकः धर्मन्त्री साङ्गसपरिवारतमेत काशी विशालाक्षी अन्नपूर्णातमेत विश्वनाथ स्वामी देवता దివ్య చరణారవిందార్పణమస్తు. అందరూ కూడా చక్కగా నమస్కారం చేసి చెప్పుకుంటూ ఉండండి. ధర్మస్య ధర్మస్య జయోస్తు జయోస్తు అధర్మస్య అధర్మస్య నాశోస్తు నాశోస్తు ప్రాణిషు ప్రాణిషు సద్భావనాస్తు సద్భావనాస్తు విశ్వస్య విశ్వస్య కళ్యాణమస్తు కళ్యాణమస్తు లోకాః సమస్తాః లోకాః సుఖినో భవంతు సుఖినో భవంతు సర్వే జనాః సర్వే జనాః సుఖినో భవంతు సుఖినో భవంతు సర్వే జనాః సర్వే జనాః సుఖినో భవంతు సుఖినో భవంతు సర్వే జనాః సర్వే జనాః సుఖినో భవంతు. సుఖినో భవంతు. మహాదేవ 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 మహాదేవ. మహాదేవ. భక్త మహాశైలందరికీ కూడా విజ్ఞప్తి. మహాశివరాత్రి పర్వదినాన్ని పురస్కరించుకొని ఓం శ్రీం హ్రీం క్లీం గ్లౌం గం గణపతయే వరవరద సర్వజనం మే వశమానజ స్వాహ స్వాహ. ఓం శ్రీం హ్రీం క్లీం గ్లౌం గం గణపతయే వరవరద సర్వజనం మే వశమానజ స్వాహ స్వాహ.
सप्त अष्टौ नव दश एकादश द्वादश प्राङ्मुखस्तिष्ठन् दशेषु नवामसो ममराति यतो निदहाति वेदः परिषदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः वैरोचनीं फलेषु जुष्टा दुर्गां देवीको शरणमहं प्रपद्ये सुतरसि तरसे नमः ूश्च पृथ्वी बहुलान उर्वे भवातो कायतनयाय शय्योः अग्ने त्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूनाम् सनः परिषदति दुर्गाणि विश्वाक्षामद्देव अनुदुरितात्यग्निः स्वाञ्जाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्व नागस्य पृष्ठमभिसंवसानो वैष्णवीन् लोकैहमादयन्ताम् तन्नो दुर्गः प्रचोदयात् ऐं क्लीं सौः ॐ नमो भगवती राजमातङ्गेश्वरी सर्वजनमनोहारिणी सर्वमुखरञ्जनी क्लीं ह्रीं श्रीं सर्वराजवशङ्करी सर्वस्त्रीपुरुषवशङ्करी सर्वदुष्टमृगवशङ्करी सर्वसत्त्ववशङ्करी सर्वलोकवशङ्करी अभीष्टं मे सर्वजनं मे वशमानज स्वाहा सौं क्लीं ऐं श्रीं ह्रीं ऐं ॐ स्वाहा करिष्यमाणा सूचित सूचिता भावित भाविता आगामी आगामी वर्तमान वर्तमान वर्तिष्यमाण वर्तिष्यमाना दुष्टारिष्ट दुष्टारिष्टा परिहारद्वारा परिहारद्विधिं कुरु कावेरी तुङ्गभद्राद कृष्णवेणीत गौतमी भागीरथे च विख्याताः पञ्चगङ्गाः प्रकीर्तिताः आयान्तु देवपूजार्थं दुर्दक्षयकारकाः कलतोदकेन पूजाद्रव्याणि सम्प्रोक्ष्य एवं सम्प्रोक्ष्य आत्मानं च सम्प्रोक्ष्य तदङ्ग मूर्त्यावाहनं कलशस्थापनं करिष्ये यन्त्रमध्ये कलशं निक्षिप्य भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षजोलमक्षरं काशिकापुरानिदाधकालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं हेमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थिरं समस्तलोकनिग्रहं निक्वणन् मनोज्ञहेम किङ्किणीलसत्कटिं
काशिकापुराधिनाथ कालभैरवं भजे धर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णकेशपाशशोभिताङ्गनिर्मलं काशिकापुराधिनाथ कालभैरवं भजे रत्नपादुका प्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतन्निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रभूषणं काशिकापुराधिनाथ कालभैरवं भजे अट्टहाजभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशातनम् अष्टदिद्धिदायकं कपालमालिकाधर काशिकापुराधिनाथ कालभैरवं भजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासिलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधकं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवं नमः पार्वतीपतये हर हर महादेव हर कालभैरव भगवान की जय जाताञ्जलिष्यमाणाञ्च सत्ये प्रतिष्ठिताम् अथर्वभितुं मे गोपाय रसमन्नमिहायुषे धायोषि तदनो आयन्नः पितृं गृणो यद्वस्य पशून्मे गोपाय विपादो ये च दुष्मदः आशभाश्च य इहाग्ने एकैकसभाशुका सभां मे गोपाय लक्ष्मीराष्ट्रस्य या मुखे दयामास गोधृजामसि महाराज्ञी जया जय जय पार्वतीपतये हर हर महादेव हर नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमः स्वाहा नमो गणेभ्यो गणपतिभ्यश्च वो नमः स्वाहा नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः स्वाहा नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमः स्वाहा नमो रथेभ्यो रथेभ्यश्च वो नमः स्वाहा नमो रथेभ्यो रथपतिभ्यश्च वो नमः स्वाहा नमः सेनाभ्यः सेनानिभ्यश्च वो नमः स्वाहा नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमः स्वाहा नमस्तक्षभ्यो रथकारेभ्यश्च वो नमः स्वाहा नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः स्वाहा नमः पुण्यश्रेणक्तु विश्वतः अथाय इषस्तवारे अस्मन्निधेहितो हिरण्यवाहवे सेनान्ये दिशाञ्जपदरे नमः नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमः स्पिण्डरत्विषेमदेपधीनां पदरे नमः नमामभ्यसाय विव्याधिनेन्नानां पतये नमः हरिकेजाजोपवीतने पुष्टानां पदरे नमः भवस्य हेत्यै जगतां पतये नमः दाविने क्षेत्राणां पदरे नमः सोताय हन्त्याय वनानां पतये नमः रोहितानस्थपदरे वृक्षाणां पदरे नमः मन्त्रिणे वाणिजाय कक्षाणां पतये नमः भवन्दरे वारिवस्कृताजौषधीनां पदरे नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमः रत्नवीताय धावते सत्वनां पदरे नमः सहमानाय निव्याधिनां
व्याधिनीनां पतये नमः भागिन शङ्गिणे स्तेनानां पतये नमः निषङ्गिन इषधिमते तस्कराणां पतये नमः वन्दते परिवन्दते स्तारूणां पतये नमः निचेरवे परिचरायारण्यानां पतये नमः दृगाभिभ्योऽधिकगुंसद्भ्योमुष्टदां पतये नमः मासिमद्भ्यो नक्तञ्जरद्भ्यः प्रगन्तानां पतये नमः नेषिणे गिरजलालकलिञ्जानां पतये नमः इषमद्भ्यो धन्वाविभ्यश्च वो नमः दन्वाणेभ्यः प्रचतुधानेभ्यश्च वो नमः आर्यच्छद्भ्यो विषयद्भ्यश्च वो नमः स्यद्भ्यो विद्यद्भ्यश्च वो नमः आदेनेभ्यश्च यानेभ्यश्च वो नमः नमस्वपद्भ्यो जाग्रद्भ्यश्च वो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमः सभाभ्यः सभापतिभ्यश्च वो नमः अश्वेभ्योऽश्वपदिभ्यश्च वो नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमः गणाभ्यश्च गोहतेभ्यश्च वो नमः वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमः व्रातेभ्यो व्रातपदिभ्यश्च वो नमः गणेभ्यो गणपतिभ्यश्च वो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः महद्भ्यः क्षुल्लकेभ्यश्च वो नमः रथेभ्यो रथेभ्यश्च वो नमः रथेभ्यो रथपतिभ्यश्च वो नमः सेनाभ्यः सेनानिभ्यश्च वो नमः शत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमः तक्षभ्यो रथकारेभ्यश्च वो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमः जगृभ्यो धन्वकृभ्यश्च वो नमः मृगयेभ्यश्वनिभ्यश्च वो नमः स्वपदिभ्यश्च वो नमः भवाय च रुद्राय च शर्वाय च पशुपतले च नीलग्रीवाय च दिगन्धाय च वर्तिने च उजुप्तकेशाय च सहस्राक्षाय च शतधन्वने च गिरिशाय च शिपिष्टाय च मेढष्टमाय च सुमते च ह्रस्वाय च वामनाय च बृहते च वर्षीयसे च वृद्धाय च संवृद्धने च अग्र्याय च प्रथमाय च आशवे च चिराय च शीघ्रयाय च शेभ्याय च ऊर्म्याय च वस्वन्याय च तस्याय च द्वीप्याय च ज्येष्ठाय च कनिष्ठाय च पूर्वजाय च परजाय च मध्यमाय च पगल्भाय च जघन्याय च बुद्धियाय च भ्याय च प्रतिशर्याय च याम्याय च क्षेम्याय च पर्याय च खल्याय च श्लोक्याय च वधान्याय च लावण्याय च कक्ष्याय च शवाय च प्रतिष्ठवाय च सुषेणाय च सुरधाय च शूराय च वभिन्दते च वर्मिणे च वरोधिने च बिल्मिने च कवचने च श्रुताय च श्रुतसेनाय च आनन्दभ्याय च हनन्याय च धृत्नवे च प्रमर्शाय च धोताय च प्रहिताय च निषङ्गिने च शिधिमदे च तीक्ष्णे च वेजारुधने च स्वायुधाय च सुधन्वने च सत्याय च पथ्याय च काट्याय च नेप्याय च सूत्याय च तरस्याय च नाट्याय च वैशन्दाय च कूप्याय च वट्याय च वर्ष्याय च वर्ष्याय च मेघ्याय च विद्युत्याय च ईध्र्याय च दप्याय च वात्याय च रेश्म्याय च वास्तव्याय च वास्तुपाय च सोमाय च रुद्राय च आम्राय च अरुणाय च शृङ्गाय च पशुपतये च उग्राय च भीमाय च अग्रे वधाय च दूरे वधाय च चन्द्रे रहनीयसे च वृक्षेभ्यो हरिकेशेभ्यः ताराय शम्भवे च मयो भवे च शङ्कराय च मयस्कराय च शिवाय च शिवतराय च तीर्थ्याय च कूल्याय च भार्याय च भार्याय च प्रदरणाय चोत्तरणाय च आधार्याय च लात्याय च शष्प्याय च फेन्याय च कत्याय च प्रवाह्याय च हिरण्याय च प्रपथ्याय च कौशलाय च क्षयनाय च वर्धिने च पुलस्तरे च गोष्ठ्याय च गृह्याय च कल्प्याय च गेह्याय च काट्याय च गक्वरेष्ठाय च हृदयाय च निवेश्प्याय च संयाय
रथस्यार्च शुष्क्याय च हरत्याय च लोप्यार्च लप्यार्च सूर्म्याय च सूर्म्याय च पन्यार्च पन्नसत्यार्च नमो रमाणाय च भिघ्नते च आख्यते च रमनदान विस्मर्तेन मित्रावरुणादजेथे विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमहादेवाय मुहूर्तकाले सूर्यादीनां नमानां ग्रहाणाम् आनुकूल्यफलसिद्धिरस्तु। अर्त्विजोमार्जयन्तां दक्षिणायां दिशमादाः पितरो मार्जयन्तां प्रतीच्यां दिजुगुहाः पशवो मार्जयन्तां दीच्यां दिश्यापो औषधयो वनस्पतयो मार्जयन्तां ऊर्ध्वायां दिशेग्नः संवत्सरो यज्ञपदं मार्जयन्तां येन देवाः पवित्रेण आत्मानं प्रणते सदा तेन सहस्रसारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रौ शतोद्यामपोहरन्मयो तेन ब्रह्मविदो वयं भूतं सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः कामिदार्थप्रदायिने श्रीगिरीशाय देवाय मल्लिनाथाय पार्वतीपदे हर हर महादेव हर आशीश्वेश्वर भगवान की विघ्नेश्वर भगवान की ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रक्षाल्या
गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः हृदयगेताय नमः पद्मनाभाय नमः दामोदराय नमः दंकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः यथास्थानमुपक्वयते स्वामिन् सर्वजगन्नाथ यावत् पूजावसानकौ आनुकूल्य फलसिद्धिरस्तु ओम ध्रुवाद्योर्ध्रुवा पृथिवी ध्रुवं विश्वमिदं जगतो ध्रुवाः पर्वता इमे ध्रुवारादिशामयो इहैवैहिनाविष्टाः पर्वत इवानिदाननिः इंद्र इवेह ध्रुवतिष्ठा इह राष्ट्रमुधारया अभिदिष्टमृतन्यतः अधरे सन्तु शत्रवः इंद्र इव वृत्रहादिष्टा अपः क्षेत्राणि सञ्जयन् इंद्र एनमदे धरतु ध्रुवं ध्रुवेण हविषा तस्मै देवाधिप्रवण्ण अयं च ब्रह्मणस्पतिः आगम्या ओगु स्वाहा ओगु स्वाहा ओगु स्वाहा पाणिपादो प्रोक्षतचक्षुषि नाथिके श्रोत्रे ॐ यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यस्वहनं पुरस्तादु आयुष्यमग्र्यं पृथवं च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः नमः पार्वतीपतये हर हर महादेव हर भोला शंकर भगवान की विश्वेश्वर भगवान की रामलिंगेश्वर भगवान की पुनराचम्या ओगु स्वाहा ओगु स्वाहा ओगु स्वाहा विपरमृतिका सकृतपस्पृश्य यत्सव्यं पाणिं पादो प्रोक्षरजरश्चक्षुधिन्दुमे कुले ब्रह्मवर्चस्य साणी ब्रह्म कडिगिन पादम ओम नमो ब्रह्मण्य देवाय गो ब्राह्मण हिताय च जगद्धिताय कृष्णाय गोविंदाय नमो नमः स्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय सारस्वते नारायण स्वरूप वर इदं ते पाद्यमिदं ते पाद्यमिदं ते पाद्योपाद्यं मयि महो मयि यशो मयि प्रियं वीर्यं दाता उपरि अम्बशूरा विराजो दोहोसि विराजो दोहमसि यमपत्याय विराजा समुद्रं वप्रहिणो विश्वायोनिमपि गच्छता अच्छेद्र प्रजया भूया सम्मापरासे निमत्तयः नामलङ्कृत्य एवं वस्तारङ्गुदां गात्रीर्विराजसुधीमते अहं प्रयच्छामि धर्मकामार्थसिद्धये सर्वभूतादाक्षिण्यः सर्वदेवतां कन्यां प्रदास्यामि पितॄणां धारणाय वै रूपैरामया कन्यादुभ्यौ श्रीधररूपिणे स्वादकपूर्वन्तां दद्यात् तस्मै त्रिवाचकौ सावधानां गरुडध्वजो गणपति गंगाधरो गौतम गौरीशो गवला शंकर भगवान की जय। ध्रुवं ते राजा वरुणो ध्रुवं देवो बृहस्पतिः
ध्रुवन्त इन्द्रश्चाग्निश्चराष्ट्रन्धारयतान् ध्रुवम् ध्रुवेण हविषा तस्मै देवाधिब्रवन् अयम् च ब्रह्मणस्पतिः अभ्रादृग्ने वरुणापदग्ने बृहस्पते इन्द्रावद्रग्ने अस्ते समितस्सुता अघोरचक्षुरपदिग्ने शिवापदि शिवेणत्वादिक्षुषा पश्यन्वा पश्चिमया धनुमोपस्पृशन्तु त्वचन्ते కళ్యాణ మహోత్సవంలో భాగంగా స్వామివారికి మనందరం కూడా అమ్మవారిని కన్యాదానంగా చేసి ఉన్నాం. ఆ తర్వాత సుముహూర్త కార్యక్రమాన్ని పూర్తి చేసుకుని ఉన్నాం. ఓం భవస్య దేవస్య పత్న్యై నమః. ఓం సర్వస్య దేవస్య పత్న్యై నమః. దేవస్య పత్న్యై నమః. ఓం రుద్రస్య దేవస్య పత్న్యై నమః. ఉగ్రస్య దేవస్య పత్న్యై నమః. భీమస్య దేవస్య ఘోషయామ సమస్త రాజోపదార దేవపదార భక్తిపదార శక్తిపదార పూజాం పరికల్పయామి. యస్యా స్మృత్యాదన नमः पार्वती पतये हर हर महादेव। माङ्गल्यतं पुराणेन लोकरक्षण हेतुना कंठे भद्रामि सुभगे त्वं जीवशरदाक्षतम् ध्रुवन्ते राजा वरुणो ध्रुवन्देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्चराष्ट्रन्धारयतान् ध्रुवम् ध्रुवेण हविषा तस्मै अयम् च ब्रह्मणस्पतिः। नमः पार्वतीपतये हर हर महादेव हर। माङ्गल्यतन्तुनानेन लोकरक्षणहेतुना कंठे भद्रामि जुभगे त्वं जीव शरदां शतम्। माङ्गल्यधारणमुहूर्तस्य मुहूर्तोऽस्तु सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् आनुकूल्यफलसिद्धिरस्तु। చక్కగా అమ్మవారికి అయ్యవారికి తలంబ్రాల కార్యక్రమం జరుగుతూ ఉన్నది. కాబట్టి ఇక్కడ ఉండేటువంటి భక్తులు ఆన్లైన్లో ఈ సేవను వీక్షిస్తున్నటువంటి భక్త మహాశైలందరూ కూడా वादसत्यमधीमहि पशूनागो रोगमन्नस्य श्रीश्रजतां भजे यथाहमस्याद्रवग्रोसृजे पुमानो यथास्ते तृप्यते पुगुंसप्रजे प्रजा देवाजुरा हततो हन्तेति धत्तं चन्द्रमाः आपस्मप्रत्यमाभरन्नं यशो यज्ञस्य दक्षिणा यदा मे कामस्समृध्यताम् अभवो मे कामस् मे कामस्समृध्यताम्।
नमः सोमस्य दूर्यस्य दर्वलिङ्गगो स्थापयति पाणिमन्त्रं पवित्रम् नानाविधपरिमलपत्रपुष्पाक्षतान् समर्पयामि यत्पुरुषं यदधो कतधाव्य कल्पयन् मुखङ्गमस्य कौबाहो गावोरुपादावुच्यते धूपमाघ्रापयामि ब्राह्मणोऽस्य मुखमादीत् बाहुराजन्यकृतः ऊरोदस्य यद्वैश्यः पद्भ्यागो शूद्रो अजायता दीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि अमृतनैवेद्यम् चन्द्रमा मनसो जातः नामानि कृत्वाभिवदनुजदास्ते उपाकान्ताय कान्ताय कामितार्थप्रदायिने श्रीगिरीशाय देवाय मल्लिनाथाय मङ्गलम् विराजनन्दर्शयामि विराजनानन्तरं शुद्ध आचमनीयं समर्पयामि नमस्करोमि हर नमः पार्वतीपतये हर हर महादेव काशी विश्वेश्वर भगवान की काशी विश्वेश्वर भगवान की काशी विश्वेश्वर भगवान की पुण्डरीकाक्ष नमः आचम्य केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः हृषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः वासुदेवलिंगाय नमः हिरण्याय नमः हिरण्यलिंगाय नमः सुवर्णा द्वादशवारमभमन्त्रिणा आधारे संस्थाप्य तदङ्गपीठार्चनं करिष्ये ओम पीठस्य पूर्वद्वारे ओम ह्रीं शिवविष्टाय नमः ओम ह्रीं अंबिकानाथाय नमः इंद्राय नमः त्रिशूलाय नमः आग्नेयद्वारे नीराजनन्दरसजामि अनन्तरवाचमनीयो समर्पयामि नमस्करोमि नमः पार्वतीपतये हर हर महादेव जाताय वै नमः नमः भवे भवेनाति भवे भवस्वमा भवोद्भवाय नमः स्नपयामि ओम दधिक्रावण्णो अकारशो विष्णोरस्वस्य वाजिनः सुरभिनो मुखाकरत्रण आयोगो शतावर्षतो देवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतनमनाय नमो मनोन्मनमो सूर्यस्य रश्मिभिः भूयेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः स्मपयामि दारदारते मधुक्षरन्ति हिन्दवः सन्तोषधीरग्नमुदाशसि मधुमत्वार्थिवगोरजः वनस्पतिर्मधुमागो अस्तु सूर्यः रुद्राय विद्महे महादेवाय धीमहि स्नपयामि ओम स्वादुर्पवस्वधिर्येतु नाम्ने मित्राय वर्णाय वायवे बृहस्पतये मधुभागोरदाभ्यः सर्वविद्यानामीश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणो
ब्रह्मा शिवो मे अस्तु तदा शिवो शङ्करेण स्तपयामि फलोदक स्नानं याः फलितोकशमानो अस्य शरीरतः रुद्रभावितो वधे हविष्मन्दो नमः सत्यपदे जलस्पदे विष्णुं पुष्टंग्रामे अस्मन्नादरो उडानो रुद्रादो नामकस्पदे क्षयत्वीराय नमसामधेमदे यच्छन्जयो सुमनराज्ये विजातस्यामदवरत्रप्रणीदो मानव महान्तमतमानो भगम्मानमुच्यन्तमतमानोचितो मानवधे पितरं मोदमातरं प्रियामानस्तनवोर्देर्यः मानस्तोगेदन येमान आयुषमान अघोषमान आत्मेजनीर्यः वीरान्मानो रुद्रभा सर्वविद्यानामीश्वर सर्वभूतानां ब्रह्मा शिवो मे अस्तु यप्पोदं मजादेव परिपूर्णं तदस्तुते अनेन अन्योन्य सहायेन आचरितं रुलिङ्गार्तनेन भगवान् सर्वात्मकः सर्वं श्री सांगदपरिवारतमेत षोडतामृतहितमहात्रिपुरतुन्दरेतमेत महालिङ्गपरमजवः सुप्रीणातो सर्वं श्री परमेश्वर दिव्य चरणारविन्दार्पणमस्तु। అందరూ కూడా నమస్కారం చేసుకొని చెప్పుకోండి।